नमस्कार मित्राणि, शुभसन्ध्या। तो अद्य वयं चर्चां कुर्मः महाकवि भर्तृहरिः पुनश्च तस्य कृतीनां विषये। यथा वयं जानीमः एव भर्तृहरेः कृतित्रयं भवति यथा प्रारम्भिकसमये नीतिशतकं, पुनश्च तदनु शृङ्गारशतकं, पुनश्च वैराग्यशतकम्। एवं प्रकारेण तस्य कृतित्रयं भवति। अतः तस्य कृतीनां विषये सामान्यरूपेण संक्षेपेण चर्चां कुर्मः, तस्य जीवनचरित्रं संक्षेपेण चर्चां कुर्मः, पुनश्च परीक्षोपयोगी ये प्रश्नाः भविष्यन्ति तान् प्रश्नान् अपि चर्चां कुर्मः एव। तर्हि अचिरात् एव आरम्भं कुर्मः। ततः पूर्वं ये केऽपि सम्प्रति पश्यन्तः सन्ति, यदि सम्यक् भवति तर्हि भवन्तः अग्रे अपि सम्प्रसारयितुम् अर्हन्ति। संस्कृतसाहित्यस्य ये केऽपि अस्माकं मुख्यकवयः आसन् तेषां सर्वेषां सम्पर्के अस्माकं चर्चा सम्प्रति समाप्ता एव। अद्य भर्तृहरेः जीवनं पुनश्च कृतीनां सम्पर्के चर्चयाः अनन्तरमेव सम्पूर्णं सत्रं समाप्तं भवति। अग्रे प्रत्येककवीनामेव विषये यथा कालिदासस्य मेघदूतविषये प्रश्नोत्तराणां विषये मेघदूतस्य प्रश्नानपि चर्चां कृतवन्तः, अभिज्ञानशाकुन्तलविषये चर्चा अभवत्, तथैव रघुवंशं पुनश्च कुमारसम्भवं तेषां प्रत्येक किं पुस्तकानां विषये अपि चर्चां कुर्मः एव। तेन सहितं यदि भवन्तः नियुक्तिसम्पर्के सूचनां प्राप्तुम् इच्छन्ति तर्हि भवन्तः इन्स्टाग्राम् मध्ये अनुकरणं कुर्वन्तु, पुनश्च PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविशन्तु एव। अस्तु, प्रारम्भं कुर्मः। भर्तृहरिविषये पश्यामः चेत् भर्तृहरि तु वयं जानीमः एव संस्कृतसाहित्यस्य कश्चन एव विद्वान् कविः आसीत् एव। तस्य पिता विषये यदि पश्यामः चेत् तस्य पिता भवति एव वीरसेनः। केषुचित् स्थानेषु अपि किं गन्धर्वसेन इति उल्लेखः भवति एव। अतः न चिन्तनीयः, यदि वीरसेन इति विकल्पे आगच्छति वीरसेनमिव चयनं कुर्वन्तु, यदि गन्धर्वसेन आगच्छति चेत् गन्धर्वसेन इति चयनं कुर्वन्तु एव। एवमपि कथितं भवति तस्य गन्धर्वसेनस्य अथवा वीरसेनस्य चत्वारः पुत्राः आसन्। यथा एकः प्रारम्भिकसमये भवति भर्तृहरिः, परवर्तिसमये भवति विक्रमादित्यः, पुनश्च सुभट्टवीर्यः इति। एवं प्रकारेण पुनश्च अपर एकः भवति तस्य कन्या मैनावती इति। एवं प्रकारेण चत्वारः सन्ततयः आसन् इति वक्तुं शक्नुमः एव। परवर्तिसमये भवन्तः अपि द्रष्टुम् अर्हन्ति, जम्बूद्वीपस्य अधिपति एकमात्रपुत्री सुशीला एव भर्तृहरेः एव किं तद् भवति माता भवति एव। क्षणमेकं। हाँ, अधिपस्य पुत्रसन्ततिः न आसीत्, अतः सः भर्तृहरेः कृते एव राज्यमपि प्रयच्छति। भर्तृहरिः तस्य राजधानीं कुत्र करोति इति कदाचित् प्रश्नः भवितुम् अर्हति। भर्तृहरेः राजधानी आसीत् उज्जयिनी, एतत् स्मरणे स्थापयन्तु। भर्तृहरेः राजधानी कुत्र आसीत् इत्युक्ते उज्जयिनी एव आसीत्, तथैव विक्रमादित्यस्यापि समानं भवति एव। अतः स्मरणे स्थापयन्तु भर्तृहरेः राजधानी उज्जयिनी इति। परवर्तिसमये स किं भवति विक्रमादित्यमेव राज्यं दत्त्वा एव सुभटं सेनापतिं पदं नियोज्य एव किं करोति, स सन्यासी भवितुमेव गच्छति एव, बैरागी भवति एव अनन्तरमेव। केषुचित् मराठीग्रन्थेषु यदि पश्यामः चेत् तदेव अहम् उक्तवान् यत् गन्धर्वसेनविषये तस्य पितुः नाम यद्यपि वीरसेन इति आसीत्, तथापि केषुचित् मराठीग्रन्थेषु वयं पश्यामः प्रायः तस्य पितुः नाम गन्धर्वसेन इति भवति एव। पुनश्च गन्धर्वसेनस्य चतस्रः पत्न्यः आसन्, तेषु एव क्षम्यतां चतस्रः पत्न्यः आसन्, तेषु गन्धर्वसेनः प्रथमपुत्रः भर्तृहरिः आसीत्, अतः तस्य कृते एव राज्यं दीयते इति उल्लेखः आसीत् एव। कृतीनां विषये सामान्यरूपेण पश्यन्तु, कृतित्रयमेव तस्य अस्ति, यथा शृङ्गारशतकं, पुनश्च वैराग्यशतकं, पुनश्च नीतिशतकम् इति। तेन सह व्याकरणशास्त्रे अपि तस्य योगदानम् अत्यन्तं महत्त्वपूर्णम् आसीत्। यथा वाक्यपदीयम् इति एकः ग्रन्थः अपि तस्य नाम्ना संस्कृतव्याकरणक्षेत्रे अपि प्रसिद्धः भवति एव। प्रारम्भिकसमये पश्यन्तु शृङ्गारशतकम् इति। शृङ्गारशतकम् इत्युक्ते शतकत्रयम् इति कदाचित् प्रश्नः आगच्छति, शतकत्रयाणामपि रचनाकारः कः इति। तत्र भवन्तः वक्तुम् अर्हन्ति शतकत्रयाणामपि रचनाकारः भवति भर्तृहरिः इति। शृङ्गारशतके किं वास्तविकरूपेण उल्लेखः भवति, शृङ्गार इति पदमेव दृष्ट्वा भवन्तः अवगन्तुं शक्नुवन्ति अत्र कीदृशः विषयः भवेत् इति। अत्र स्त्रीसौन्दर्यविषये, प्रणयलीलाविषये, पुरुषहृदयवशीकरणविषये, पुनश्च अनुभवादिविषये एव स्वकीयग्रन्थे एव लिखितवान्। अर्थात् त्रिषु शतकेषु यदि वयं पश्यामः चेत् त्रिषु शतकेषु एव किम् अनुमीयते, यत् स्वजीवनस्य अनुभवमेव स तत्र उल्लेखं करोति। यथा शृङ्गारशतके स्त्रीणां सौन्दर्यं कथं भवति, पुरुषाणां वशीकरणं कथं स्त्रियः करिष्यन् इत्यादि विषये तत्र उल्लेखः अस्ति एव। परवर्तिविषये किं वदति, भर्तृहरिः स्वस्य यौवनावस्थायामेव तद् लिखितवान् एव इति बहूनां मतं भवति। परवर्ती अस्ति पश्यन्तु वैराग्यशतकम् इति। वैराग्यशतके भवन्तः द्रष्टुम् अर्हन्ति
वैराग्यशतके आशापाशविमुखता उच्चनीचतारतम्य पुनश्च लाभालाभ निवृत्ति इत्यादि विषये एव तत्र सम्यक् रूपेण उल्लिखितः अस्ति। एतद् पुस्तकं भर्तृहरिः स्वकीय इत्युक्ते वृद्धावस्थायां लिखितवान् इति बहूनां मतं भवति एव। परमेकम् अस्ति एव तद् महत्त्वपूर्णं कृतिः भवति, यद् भवति नीतिशतकम् इति। नीतिशतके विवेक हितचिन्तनं ज्ञानसन्धानं ज्ञानसाधनं शौर्यधैर्यविवरणं शान्तत्वम् इत्यादि विषये उल्लिखितं भवति। नीतिशतकमपि मुक्तककाव्यविधायामपि गणनां भवति। मुक्तककाव्य सन्दर्भे अपि तद् नीतिशतकमपि आगच्छति एव। कदाचित् एतद् वानप्रस्थ दशायाम् इत्युक्ते यदा सः राज्यं त्यक्त्वा गच्छेत् तस्मिन् समये एव एतत् पुस्तकं लिखितवान् इति बहूनामेव मतं भवति एव। नीतिशतके किं भवति तत्र मुख्यरूपेण यदि वयं पश्यामः मूर्खस्य निन्दा विदुषः दुर्जनस्य कृते स्वजनस्य कृते दैवस्य कृते एतेषां विषये एव तत्र उल्लेखं भवति एव। तत्र दशविभागाः सन्ति, यथा मूर्खपद्धति, विद्वत्पद्धति, मानसपद्धति, अर्थपद्धति, दुर्जनपद्धति, सुजनपद्धति, परोपकारपद्धति, धैर्यपद्धति, देवपद्धति, कर्मपद्धति, एवं प्रकारेण तत्र दशविभागाः दृश्यन्ते एव। मङ्गलचरणम् एतद् अस्ति, एतदपि भवन्तः द्रष्टुं शक्नुवन्ति। नीतिशतकस्य एव दिक्कालादि अनविच्छिन्न अनन्तचिन्मात्तमूर्तये स्वानुभूते एकमानाय नमः शान्ताय तेजसे, एतद् भवति एव मङ्गलाचरणं नीतिशतकस्य। पुनश्च केचन महत्त्वपूर्णश्लोकाः सन्ति। स्वैत्तम् एकान्तगुणविधात्रा विनिमित्तं छादनम् अज्ञातायाः विशेषस्य सर्वविधां समाजे विभूषणं मौनपण्डितानाम् इति सप्तमश्लोकमस्ति। एवं प्रकारेण बहवः श्लोकाः सन्ति, यथा किञ्चित् अज्ञो दीपैव मदान्ध समभवम्, एतत् श्लोकः अस्ति इत्युक्ते नीतिशतकस्य अष्टमश्लोकं। प्रमुखतः अत्र 8,100 श्लोकाः सन्ति। प्रसिद्धं श्लोकं यथा साहित्यसङ्गीतकलाविहीनः साक्षात् पशुपुच्छ विषाणहीनः तृणं न खादन् अपि जीवमान् तद्भागधेयं परमं पशूनाम्, एतत् किम् अस्ति तस्य 12 श्लोकः भवति। एवं प्रकारेण बहवः श्लोकाः सन्ति। सम्प्रति प्रश्नानां विषये चर्चाम् आरम्भं कुर्मः एव। भर्तृहरिः एकाधारेण कवि दार्शनिक देश्च आसीत्। भर्तृहरिः एकाधारेण सः एकः कविः आसीत्, दार्शनिकः अपि आसीत्, पुनश्च तेन सह सः किम् आसीत्, नाट्यकारः, आलङ्कारिकः, पद्यकविः अथवा वैयाकरणिकः इति। सम्यक् विकल्पः अत्र भवति वैयाकरणिकः आसीत् सः। भर्तृहरिः एकाधारेण कविः दार्शनिकः वैयाकरणिकः आसीत्। इत्युक्ते किमर्थम् इत्युक्ते तस्य वाक्यपद्यकारणात् प्रसिद्धं प्राप्नोति एव। परवर्ती प्रश्नं पश्यामः, वाक्यपद्यं केन रचितम् इति प्रश्नं करोति। वाक्यपद्यं यदस्ति तस्य रचनाकारः कः अस्ति? आनन्दवर्धन आचार्येण, भर्तृहरिणा, कालिदासेन अथवा विशाखदत्तेन? अत्यन्तः सरलः प्रश्नः एव अस्ति। वाक्यपद्यस्य रचनाकारः कः भवति इत्युक्ते एतेषु वाक्यपद्यस्य रचनाकारः भवति भर्तृहरिः इति। एतत् सम्यक् विकल्पः भवति भर्तृहरिः एव। परवर्ती प्रश्नः अस्ति, एतेषु किं न भर्तृहरिद्वारा विरचितम् इति। भर्तृहरिद्वारा विरचितम् एतेषु किं न भवति? नीतिशतकं, शृङ्गारशतकं, ऋतुसंहारः अथवा वैराग्यशतकं? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? ऋतुसंहारः एव भवति। तस्य एतेषु कृतिः एका न भवति। यतोहि ऋतुसंहारः कस्य कृतिः भवति इत्युक्ते कालिदासस्य कृतिः एव भवति। ऋतुसंहारः खण्डकाव्यम् एकं भवति, प्रथममपि काव्यम् इति बहूनां मतमपि भवति एव। शृङ्गारशतकम् एकं कीदृशं काव्यं? कथाकाव्यं, गीतिकाव्यं, खण्डकाव्यम् अथवा नीतिकाव्यं? वक्तुं शक्नुमः एव अत्र शृङ्गारशतकम् एकं कीदृशं काव्यम् इति। शृङ्गारशतकम् एकं किं भवति? शृङ्गारशतकम् एकं भवति अस्माकं गीतिकाव्यम् इति। नीतिकाव्यं न, नीतिकाव्यं नीतिशास्त्रमेव भवति, खण्डकाव्यं तु न भवति, अतः सम्यक् विकल्पः भवति गीतिकाव्यम् इति। परवर्ती प्रश्नः अस्ति, रे रे चातक सावधान मनसा मित्रं क्षणश्रूयन्तां ममभाः बहवः वसन्ति गगने सर्वे अपि। एषः श्लोकः नीतिशतकस्य 51 इत्युक्ते 51तमः श्लोकः भवति एव। पूर्णं श्लोकं वदामि। रे रे चातका सावधानमनसा मित्रं क्षणं श्रूयताम् अम्बोधः बहवो वसन्ति गगने सर्वेऽपि नैकादृशाः किञ्चिद् वृष्टिभिः आर्द्रयन्ति धरणिं गर्जन्ति केचिद् वृथा यं यं पश्यति तस्य पुरतो मा ब्रूहि दिनं वच। एतत् श्लोकं पूर्णं भवति।
कुतः गृहीतः अस्ति इत्युक्ते एतत् श्लोकः गृहीतं भवति नीतिशतकात् एव। एकवारं पुनश्च वदामि, स्मरणे स्थापयन्तु, सम्भाव्यस्थाने अपि लिखित्वा स्थापयन्तु, अन्यथा नीतिशतकस्य PDF भवन्तः टेलिग्राम् तः अपि प्राप्तुम् अर्हन्ति। तत्र 51 श्लोकः भवति। प्रथमवाक्यद्वयं तु लिखितमस्ति, रे रे चातक सावधान मनसा मित्रं क्षणं श्रूयताम्, अम्भोदा बहवो वसन्ति गगने सर्वे अपि नैकादृशः, केचित् वृष्टिभिः आद्रयन्ति धरणिं गर्जन्ति केचित् वृथा, यं यं पश्यसि तस्य तस्य पुरतो मा ब्रूहि दिनं वचः। परवर्ती श्लोक अस्ति, किं कन्दर्पसरं कन्दर्थशिरे कोदण्डे टङ्करात्थितं, रे रे कोकिल कोमल कलरवं किंवा वृथा जलसि इति श्लोको कस्मात् आनीतः भवति। भवन्तः श्लोकमपि दृष्ट्वा अवगन्तुं शक्नुवन्ति श्लोकः कुतः स्यात् इति। नीतिशतकात्, शृङ्गारशतकात्, वैराग्यशतकात्, कादम्बर्याः। क्षम्यतां, श्लोक इदं तु नीतिशतके नास्ति, अपि तु एतत् श्लोकं भवति शृङ्गारशतकात् एव गृहीतं भवति। भवन्तः द्रष्टुम् अर्हन्ति एव, अत्र कन्दर्प इति शब्दमस्ति। कन्दर्पशब्दात् भवन्तः ज्ञातुं शक्नुवन्ति एतत् किं शृङ्गारशतकात् एव गृहीतं भवति इति। परवर्ती प्रश्नः अस्ति, रोगे रोगभयं कुले कुले च्यूतभयं, वित्तेन नृपाद्भयं, माने जैनभयं, वले रिपुभयं, रूपे जरया भयम् इति श्लोकः कुतः आनीतः अस्ति एव। एकवारं स्पष्टरूपेण पुनरेकवारं भवन्तः द्रष्टुम् अर्हन्ति। रोगे रोगभयं, कुले च्यूतभयं, वित्ते नृपाद्भयं, माने जैनभयं, वले रिपुभयं, रूपे जरया भयम् इति श्लोकः कुतः आनीतः अस्ति। चत्वारि विकल्पाः, नीतिशतकः, शृङ्गारशतकः, वैराग्यशतकः अथवा कादम्बरी। पश्यामः चेत् एतत् श्लोकः कुतः गृहीतः भवति इत्युक्ते वैराग्यशतकात् एव गृहीतं भवति। परवर्ती प्रश्नः अस्ति, शृङ्गारशतकः इति काव्यस्य रचयिता अस्ति। अत्र नास्ति एव, अत्यन्तः सरलः प्रश्नः एव अस्ति। शृङ्गारशतकस्य काव्यस्य रचयिता एतेषु कः भवति? भर्तृहरि, भारवी, विष्णुशर्मा, कालिदासः? नास्ति कस्यापि सन्देहः अत्र भवेत् एव। शृङ्गारशतकस्य रचनाकारः भवति भर्तृहरि इति। परवर्ती अस्ति, वैराग्यशतक काव्यस्य रचयिता कः? अत्यन्तः सरलः प्रश्नः भवति एव। भारवी, भर्तृहरि, कालिदास, शूद्रक? अत्र सम्यक् विकल्पः किं भवति? भर्तृहरिः भवति वैराग्यशतकस्य रचयिता इति। नीतिशतककाव्यस्य रचयिता अस्ति। अत्यन्तः सरलः प्रश्नेरेव पुनरेव आगच्छति। नीतिशतककाव्यस्य रचयिता भवति समानमेव भर्तृहरिः भवत्येव नीतिशतकस्य रचनाकारः। भर्तृहरिः नृपः आसीत्, उज्जयिनी, मगध, भारत, मथुरा। चत्वारि विकल्पाः सन्ति। कस्य प्रदेशस्य एव सः नृपः आसीत्? उज्जयिनी तस्य राजधानी आसीत्, अतः अत्र सम्यक् विकल्पः भवति उज्जयिनी इति। भर्तृहरिः नृपः आसीत् अथवा राजा आसीत् उज्जयिनी प्रदेशस्य, अथवा उज्जयिनी तस्य राजधानी आसीत् इति स्मरणे स्थापयामेव। भर्तृहरेः पत्नी आसीत् पिङ्गला, सिङ्गला। चत्वारि विकल्पाः, पिङ्गला, सिङ्गला, डिङ्कला, इङ्गला इति। तत्र सम्यक् विकल्पः किं भवति? पिङ्गला इति एव तस्य पत्नी भवति। यत्र सा क्षुब्धा भूत्वा एव सः किं करोति एव, उज्जयिनीं त्यक्त्वा एव गच्छति। वैराग्य इत्युक्ते वानप्रस्थजीवनम् आचरति एव। कस्य कृते इत्युक्ते पिङ्गलायाः कृते एव। परवर्ती प्रश्नं पश्यन्तु। मुक्तकाव्यं परम्परायाम् अग्रणी कविः अस्ति। यदा अस्माकं मुक्तककाव्ये इति अस्ति परम्परा, तत्र अग्रणी कविः कः अस्ति? भर्तृहरिः, कालिदास, नारायणशर्मा अथवा भारवी इति चत्वारि विकल्पाः सन्ति। मुक्तककाव्यपरम्परायाम् अग्रणी कविः कः भवति? भर्तृहरिः, कालिदास, नारायणशर्मा अथवा भारवी? वदामः अत्र सम्यक् विकल्पः किं भवति? 13 प्रश्नः अस्ति। सन्देहः नास्ति एव, अत्र मुक्तककाव्यपरम्परायाम् अग्रणी कविः भवति भर्तृहरिः इति। तस्यैव नीतिशतकमेव मुक्तककाव्येषु एव प्रथमं मुक्तककाव्यं भवति। पुनश्च प्रसिद्धम् अपि प्राप्नोति, प्रसिद्धम् अपि भवति। अतः सम्यक् विकल्पः अत्र किं भवति? मुक्तककाव्यपरम्परायाम् अग्रणी कविः भवति भर्तृहरिः इति। परवर्ती प्रश्नं पश्यामः। परवर्ती प्रश्नः अस्ति, भर्तृहरेः गुरुः आसीत् रामानन्दः, गोरखनाथः, सहजनाथः अथवा हरिहरनाथः इति। चत्वारि विकल्पाः सन्ति। वदामः सम्यक् विकल्पः किं भवति? भर्तृहरेः गुरुः एतेषु कः आसीत्? रामानन्दः, गोरखनाथः, सहजनाथः अथवा हरिहरनाथः? पश्यामः चेत् अत्र किं भवति? सम्यक् विकल्पः भवति भर्तृहरिः गुरुः आसीत् एव। अत्र गोरखनाथः इति एव तस्य गुरुः आसीत् वास्तविकरूपेण। अतः सम्यक् विकल्पः भवति द्वितीयविकल्पः गोरखनाथः इति। परवर्ती प्रश्नः अस्ति, पश्यन्तु। नीतिशतकं काव्यम् अस्ति एकं, कीदृशं काव्यं? खण्डकाव्यं, मुक्तककाव्यं, लघुकाव्यम् अथवा महाकाव्यम् इति।
पूर्वमपि अस्माकम् अत्र चर्चा एव विहिता आसीत् एव किम् अस्माकं मुक्तककाव्यविषये। अतः अत्र सम्यक् विकल्पः किं भवति, मुक्तककाव्यमासीत् नीतिशतकम् इति। यतोहि पूर्वमपि अस्माकं चर्चा अपि अभवत् एव, तत्रापि वयं ज्ञातवन्तः यद् मुक्तककाव्येषु श्रेष्ठकविः अथवा अग्रणीकविः कः भवति इत्युक्ते भर्तृहरिः भवति। अतः नीतिशतकं कीदृशं काव्यम् इत्युक्ते मुक्तककाव्यं भवति। नीतिकाव्यम् इति वक्तुमपि शक्नुमः एव, गीतिकाव्यमपि वक्तुं शक्नुमः, केवलं नीतिकाव्यम् इति न, गीतिकाव्यम् इति वक्तुं शक्नुमः, मुक्तककाव्यम् इति वक्तुं शक्नुमः एव। अतः सम्यक् विकल्पः भवति अत्र मुक्तककाव्यम् इति। परवर्ती प्रश्नः अस्ति, पश्यन्तु 16 प्रश्नः। कं ब्रह्मापि न रञ्जयति इति, अज्ञं विशेषज्ञम् अहङ्कारिम् अथवा ज्ञानलब्धु विदग्धम् इति। मन्ये एतत् तृतीयश्लोकः भवति एव नीतिशतकस्य, यावत् मम स्मरणे आगच्छति। पूर्णं श्लोकम् एकवारं वदामि। अज्ञं सुखमाराध्य सुखतरम् आराध्यते विशेषज्ञः, ज्ञानलब्धो विदग्धं ब्रह्मापि नरं न रञ्जयति। अत्र तृतीयश्लोकः अस्ति, नीतिशतकस्य एव तृतीयश्लोकं भवन्तः द्रष्टुं शक्नुवन्ति। अत्र वास्तविकरूपेण किं वदति, श्लोके अज्ञं सुखम् आराध्य, अर्थात् यः अज्ञः अस्ति, यः मूर्खः इति वक्तुं शक्नुमः एव। मूर्खः न, अज्ञः इत्युक्ते यस्य ज्ञानं नास्ति, तं वयं सामान्य इत्युक्ते सामान्यप्रयत्नेन तं बोधयितुं शक्नुमः। यदि कश्चन किम् अस्ति विशेषज्ञः अस्ति, तं इतोपि सरलरूपेण बोधयितुं शक्नुमः। ज्ञानलब्धो यः विदग्धं भवति, तं ब्रह्मापि स्वयम् आगच्छति चेत् सः अपि तस्य किमपि कर्तुं न शक्नोति। अतः सम्यक् विकल्पः किं भवति अत्र, तृतीयविकल्पः ज्ञानलब्धो विदग्धम् इति। परवर्ती भवति मौनं मूर्खं, मौनं किम् अस्ति, भूषणमस्ति, दूषणमस्ति, उष्णमस्ति अथवा अलङ्कारः अस्ति। प्रश्नः अपि एतदपि किं भवति, अस्माकं नीतिशतकात् अस्ति। एकवारं तद् श्लोकमपि अहं वदामि, भवन्तः अपि तद् द्रष्टुं शक्नुवन्ति एव। श्लोकं किं भवति, क्षणं, स्वायत्तम् एकान्तं गुणं विधात्रा। श्लोकसङ्ख्या भवति सप्तमश्लोकः अस्ति नीतिशतकस्य। स्वायत्तम् एकान्तगुणं विधात्रा, विनिमित्तं छादनम् अज्ञातायाः, विशेषतः सर्वविदां समाजे, विभूषणं मौनं पण्डितानाम्। इत्युक्ते एतत् श्लोकः भवति एव किं नीतिशतकस्य सप्तमश्लोकः इति। अतः वयमत्र वक्तुं शक्नुमः, अत्र मौनं किं भवति, भूषणं भवति। केषाम् इत्युक्ते मूर्खाणाम्, अपण्डितानां भूषणं भवति मौनम् इति, मूर्खाणाम् अपण्डितानाम् इति। तिम्रौ गतयो भवन्ति धनस्य वित्तस्य नरस्य मनुष्यस्य, क्षम्यतां, तिम्रगतयो भवन्ति धनस्य वित्तस्य नरस्य मनुष्यस्य इति। 18 प्रश्नः अस्ति एव। कः विकल्पः शुद्धः अस्ति वक्तुं शक्नुमः, तिम्रः गतयोः भवन्ति इति। तिम्रगतयो भवन्ति वित्तस्य एव, अतः सम्यक् विकल्पः भवति अत्र द्वितीयविकल्पः एव। परवर्ती किं वदति, जाढ्यं धियो हरति सदाचरणं, परोपकारः, सत्सङ्गतिः अथवा धैर्यः। 4 विकल्पाः सन्ति। जाढ्यं धियो हरति कस्य, सदाचरणं, परोपकारः, सत्सङ्गतिः अथवा धैर्यः इति 4 विकल्पाः सन्ति एव। अत्र सम्यक् विकल्पः भवति सत्सङ्गतिः इति। अन्तिमप्रश्नः अस्ति, द्रष्टुं शक्नुवन्ति। सन्तोषहीनस्य जीवनं भवति शान्तिपूर्णं, वैराग्ययुक्तम्, अशान्तियुक्तम् अथवा आनन्दपूर्णं। सन्तोषहीनस्य जीवनं, यस्य जीवने सन्तोषः नास्ति तस्य जीवनं कीदृशं भवति इति प्रश्नं करोति एव। अतः सम्यक् विकल्पः भवति अशान्तियुक्तम् इति। अतः सम्यक् विकल्पः भवति तृतीयविकल्पः अशान्तियुक्तम् इति। अद्य वयम् एतावत् प्रश्नान् चर्चां कुर्मः, पुनश्च आगामि सत्रे इतोपि प्रश्नान् चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवाद मित्राणि, शुभरात्रि, पुनः मिलामः।